ஸ்ரீமதே ராமானுஜாய நமஹ. ஸ்ரீமதே நிகமாந்த மகாதேசிகாய நமஹ. அடியனுடைய பாக்கியம் ராஷ்டிரிய சம்ஸ்கிருத பல்கலைக்கழகம் திருப்பதியிலிருந்து அடியனுக்கு அழைப்பு வந்து அங்கே பாஞ்சராத்திர ஆகம காரியசாலா என்று ஒரு வாரம் நடக்க இருந்தது. அதிலே முதல் நாளிலேயே அடியனை மாலையிலே நேற்று 23/12/2024 என்ற தேதியிலே ஹஸ்தம் என்ற திருநட்சத்திரத்திலே அடியனுடைய 44ஆம் பட்ட மகேஷங்கருடைய திருநட்சத்திரத்திலே ஆச்சாரிய அனுகிரகமாக சம்ஸ்கிருதத்திலே உற்சவங்களில் பரம பிரயோஜனம் என்று சம்ஸ்கிருத தலைப்பிலே உற்சவானாம் பரமார்த்தா இதி தந்திருந்தார்கள். அதை பற்றி அடியன் சம்ஸ்கிருதத்திலே உரை தந்ததை இங்கே சமர்ப்பிக்கிறோம். நீங்கள் கேட்டு என்னையும் ஆசீர்வதிக்கும்படியாக கேட்டுக்கொள்கிறேன். இப்பொழுது இந்த ஆடியோ ரெக்கார்டிங் என்பதை நாம் இப்பொழுது யூடியூபில் அப்லோட் செய்வதற்காக ப்ளே பண்ணுகிறோம். तत्र स्वागतवचांसि वयं तत्र समर्पयामः. अस्माकं विभागपक्षतश्च तेषां स्वागतं व्याहृत्य एते महानुभावाः उत्सवानां विषये पाञ्चरात्रे उत्सवाः किमर्थम् अनुष्ठेयाः, उत्सवानां परमार्थः कः? यतोहि सर्वेषामपि वैदिककर्मणां तत्र विशेषपरमार्थाः तत्र आचार्यैः उक्तमस्ति. तेषु उत्सवविषयेषु को वा परमार्थः वर्तते इत्यस्मिन् विषये ते यथामति अस्माकं सर्वेषां कृते उद्बोधयिष्यन्ति. अतः तानहम् अनुरुद्धे तिरुनारायणं महोदयान् कृपया अस्मान् सर्वानपि उत्सवविशेषान् उत्सवपरमार्थविशेषान् उद्दिश्य यथाशक्ति उद्बोधयन्ति इति सम्प्रार्थये. कथयतु आचार्याः. इदानीम् आरम्भं करोमि वा? आचार्याः आगच्छन्तु. श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि. श्रीविष्णुचित्तकुलनन्दन कल्पवल्ली श्रीरङ्गराज हरिचन्दन योगदृश्या साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्यशरणः शरणं प्रपद्ये. तत्प्रेयसः श्रवणयोरमृतायमानां तुल्यां त्वदीय मणिनूपुरसिञ्जितानां गोदे त्वमेव जननी त्वदभिष्टवार्हां वाचं प्रसन्नमधुरां मम संविधेहि. कृष्णान्वयेन दधतीं यमुनानुभावम् तीर्थैरथावदवगाह्य सरस्वतीं ते गोदे विकस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमोचः कवीनाम्. दिशन्तु मे देव सदा त्वदीयाः दयात्यरङ्गानुचराः कटाक्षाः. श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संश्रित कामधेनुम्. लक्ष्मीचरणराजीव लाक्षालक्षितवक्षसे विश्वसर्गादिलीलाय वेङ्कटः परब्रह्मणे नमः. नमो नमः सर्वेभ्यः. सुस्वागतं सर्वेभ्यः अस्यां संगोष्ठ्यां.
एवं मम अत्यंत सौभाग्यं मम भागः अपि चिरात् अभिलषितं राष्ट्रीय संस्कृत विश्वविद्यालयस्य सभासु आगन्तव्यम् इति मनीषा आसीत्। इदानीमेव सफलीकृतम् आगम विभाग अध्यक्षैः एवं रङ्गरामानुजाचार्युलु इति महाभागैः एवम् आह्वानं झटिति कृत्वा इदानीम् अत्र अस्मि। यद्यपि किञ्चिज्ञः तथापि न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमान् तच्चरणारविन्दे अकिञ्चनः अनन्यगतिः शरण्य त्वत्पादमूलं शरणं प्रपद्ये इति श्री यामुनाचार्याः स्तोत्ररत्ने साधितवन्तः। एवं मम योग्यता कापि नास्ति अपि मम परिचयः बहु कृतः महाभागैः। एवं इदानीम् अहं मम शीर्षकम् अधिकृत्य वक्तुमिच्छामि। उत्सवाः किमर्थम् इति वयं जानीमः। धर्म अर्थ काम मोक्ष इति चतुर्षु पुरुषार्थेषु मानवानां मोक्षः एव अन्तिमः पुरुषार्थः। परन्तु अस्मिन् लोके अस्माकं वासः भवति इति कारणात् धनं सम्पाद्य धर्मः कर्तव्यः इति अस्माकं कर्तव्यम् इति वदामः, ड्यूटी इति। एवम् अस्माकं निर्वाहः अपि सम्यक् भवतु इति। एवम् अत्र मोक्षः तु अस्माकं भगवत् कैङ्कर्यम् इति उच्यते। अस्मिन् लोके वा परे वा कैङ्कर्य एव मोक्ष, कैङ्कर्यमेव मोक्षः इति उच्यते। शरणागतेः परम् आचार्यस्य निकटे वयं सर्वे मोक्षम् एतद् देहावसाने मां तत्पादं प्रापय स्वयम् इति श्री स्वामी देशिकाः न्यासदशके साधितवन्तः। एवं तत् ज्ञापकं कृत्वा एवं वयम् अग्रे गच्छामः। इदानीम् अन्नमाचार्यस्य कीर्तनमेकं वक्तुमिच्छामि। तेलुगु भाषायां भवति इति भवतां रुचिकरं भवति इति चिन्तयित्वा एतीरुगननु दयसुचेडबूइनवं सोतम रामा नाथरमा भव सागरमीदनु नलिन दले क्षण रामा श्री रघुनंदन सीतारमण श्रित जन पोषक रामा कारुण्यालय भक्त वरदननु कन्नुदिकानुकुरामा क्रूर कर्ममुनु मेरक చేసి నెరములెంటుకురామా దారిద్ర్యము పరిహారము చేయవే దైవ శిఖామణి రామ। दृष्ट्या मया प्राप्ते संदर्भे चतुर्वर्षेभ्यः पूर्वं तिरुपति तिरुमला देवस्थानात् अनुग्रहः तिरुप्पावि इति श्रीप्रबन्धस्य उपन्यासः बहुषु स्थलेषु कर्तव्यः इति आज्ञा स्वीकृत्य अद्यापि इदानीम् अष्टमपद्यं तिरुप्पावि पाशनं कुर्वन् अस्मि। एवं अत्र मम शीर्षकम् उत्सवानां परमार्थः इति दत्तं। वयं तु परमार्थाः इति बहुवचने वक्तव्यम् इति मनीषा अस्ति। शिवपतिः सर्वेश्वरः श्रीमन्नारायणः भक्तानां संरक्षणार्थं तत्तद्युगाचार अनुसारेण कलियुगेऽस्मिन् अर्चावतारं करोति। तेषाम् ऐहिक आमुष्मिक कामान् पूरयितुं
भगवान् सिद्धः तस्य समाराधनाय शास्त्रद्वयम् उदितं श्री पाञ्चरात्रम् इति तत्र अन्यतरम् सर्वज्ञेन श्री वासुदेवेनैव प्रोक्तमिदं पाञ्चरात्रम् एवम् उच्यते इदं महोपनिषदं चतुर्वेद समन्वितं सांख्ययोग कृतान्तेन पाञ्चरात्रानुशब्दितम् इति नारायण मुखोद्गीतं नारदः अश्रावयत् पुरा पाञ्चरात्रस्य कृत्यस्य वक्ता नारायण स्वयम् इति सर्वे भवन्तः जानन्ति कलियुग उचितां रीतिम् आश्रित्य मनसा मया पाञ्चरात्र आह्वयं तन्त्रं यथावत् अवधारितम् इति तत्र विद्यते इत्थम् आगम प्रामाण्य प्रमाणेन नानाश्रुति मुनि वचसः सततं स्तूयमानः ज्ञानैश्वर्यः परमपुरुषः पाञ्चरात्रं व्यधत्त इति अवगम्यते किञ्च भगवता श्रीमन्नारायणेन प्रोक्तमिदम् इति हेतोः भ्रम विप्रलम्भादि रहितम् इति वयं जानीमः अत एव सर्वश्रेष्ठतमं भवति प्रथमतो भगवान् श्रीमन्नारायणः श्री सुदर्शनादि पञ्चायुध अंशभूतेभ्यः औपगायन शाण्डिल्य भारद्वाज मौञ्चयनादि महर्षिभ्यः उपदिदेश इति ज्ञायते तेभ्यः पृथक् पृथक् पञ्चदिनेषु दिवारात्रम् उपदिष्टमानत्वात् पाञ्चरात्रम् इति अभिधीयते श्री विष्णोः प्रसादनम् अथवा समाराधनं तु पाञ्चरात्र विधेनैव शक्यम् इति वयं जानीमः इदमेव भणति भगवान् स्वयमेव वेदेन पाञ्चरात्रेण भक्त्या यज्ञेन च द्विज प्राप्योऽहं नान्यथा प्राप्यः वर्षलक्षशतैरपि इति इदं च शास्त्रं बहुशः सात्विकादिभेदेन वर्तते सात्विकशास्त्रम् एव अस्माभिः उपादेयम् इति सर्वे जानन्ति एतच्च शास्त्रं दिव्यमुनिभाषित पौरुषेय भेदेन त्रिविधतया भवति तानि सात्वतं पौष्करं जयाख्यम् इति एतत् रत्नत्रयं भूमण्डले प्रधानतया प्रसिद्धेषु मम श्रीरङ्गक्षेत्रे यादवाद्रौ मम नाम्ना भवति इति समर्प्यते हस्तिशैलादिषु श्री वरदराज मंदिरे एतेषु दिव्यदेशेषु एकैकस्मिन् एकैकम् इति क्रमेण कार्यकारितया प्रचलति उत्सवाः के के भवन्ति इति वयम् इदानीं पट्टिकां दद्मः उत्सवाः प्रथमम् अवतार उत्सवः अनन्तरं महा उत्सवः इति कश्चन पवित्रोत्सवः इति प्रचितः भवति श्रीरामनवम्यादि अवतार दिनोत्सवाः अनन्तरं वसन्तोत्सवः ज्येष्ठस्नपनोत्सवः अस्माकं श्रीरङ्गे श्रीरङ्गनाथस्य बहुषु दिनेषु तिरुमज्जनं भवति श्रीमज्जनं भवति तिरुमञ्जनम् इति तमिळ् भाषायाम् एवं तत्र ज्येष्ठा नक्षत्रे केट्टै इति तमिळ् भाषायाम् एवं रोहिणी नक्षत्रे भगवान् श्रीरङ्गनाथः कृष्णः इति स्वीकृत्य कारणं तस्य कक्षौ तत्र दामोदरः इति तस्य नाम्ना यशोदया तत्र घटितं दाम तत्र विद्यते इति वयं बडु इति वदामः तत्र किञ्चित् सिम्बल् भवति एवं अनन्तरं रेवती नक्षत्रे अत्र तिरुमञ्जनं भवति श्रीमज्जनं भवति अनन्तरं रामः एव पादुकां धारयति इति कारणात् नम्पेरुमाळ् इति उत्सवविग्रहस्य तिरुमञ्जनं तु पुनर्वसु नक्षत्रे भवति प्रतिवर्षम् एवं स्नपनोत्सवः इति वदामः अनन्तरं दमनिकोत्सवः इति अस्मिन् श्रीरङ्ग दिव्यक्षेत्रे
दवनम् इति एकं पुष्पमालायां योज्यते। एवं तत्र अनन्तरं वारद्वयं तैलोत्सवः इति प्रचलति। तदा 40 दिनानि तत्र पादसेवां कर्तुं न शक्यते इति वयं वदामः। अनन्तरम् अध्ययनोत्सवः इदानीं आगामि वर्षे 2025 पञ्चविंशति वर्षे प्रथमे दिने अध्ययनोत्सवः आरम्भः। तत्र 20 दिनानि तत्र उत्सवः प्रचलति। तत्र इरापत् पहल्पत् इति मूलं 400 दिव्यप्रबन्ध पद्यानि तत्र अर्थेन सह पठ्यते। तत्र नाट्यमपि क्रियते। तत्र अरयर् सेवै इति तत्र वयं वदामः। एवं तत्र इदानीं तु धनुर्मासे अनध्ययनकालः इति कारणात् केवलं तिरुपळ्ळि इत्यपि न गीयते। तिरुप्पावै एवं तिरुपळ्ळि अनन्तरं तिरुप्पावि इति प्रबन्धद्वयमेव वयं तत्र जपं कुर्मः। एवम् अत्र अनन्तरं कल्हारकुसुमोत्सवः इति अस्ति। अनन्तरं फलोत्सवः इति विद्यते। फाल्गुणोत्सवः इति अनन्तरं प्लवोत्सवः इति एतदपि न जानाति सम्यक् अहम् अनन्तरं पृष्ट्वा वदिष्यामि। स्वापोत्सवः इति अत्रापि 300 वर्षेभ्यः पूर्वं रङ्गनायिका सन्निधेः पार्श्वे श्रीरङ्गनाथः आगत्य स्वापोत्सवः कृतः इति कारणात् पुनरपि आरब्धः। एवं अनन्तरं परिवर्तनोत्सवः इति। अनन्तरं अवतारेषु मुख्यतया श्रीकृष्ण भगवतः श्रीजयन्ती उत्सवः अत्र क्रियते। अनन्तरं महानवमी इति सरस्वती पूजा दिनात् पूर्वं क्रियते। अनन्तरं विजयदशमी उत्सवः अपि क्रियते। अस्माकं तु हयग्रीव भगवान् एव अस्माकं विद्या गुरुः इति कारणात्। अनन्तरम् अद्यापि प्रार्थनायां ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे इति अध्यक्षवागाः उक्तवन्तः। अनन्तरं दीपावळि उत्सवः अत्र प्रचलति। एवम् अनन्तरं वैकुण्ठ एकादशी इति महोत्सवात् पूर्वं कैशिकोत्सवः इति मुख्यतया उत्सवः प्रचलति। तत्र कैशिकपुराणं पठ्यते। आरात्रम् अथवा आप्रातः वर्षे यथा 65 उत्तर 300 दिनानि सन्ति तावत् अत्र वस्त्राणि तत्र भगवतः एवं भगवत्याः च कृते दीयन्ते। एवं कृत्तिका दीपोत्सवः इति गते मासे कार्तिके इति तमिळ् भाषायां वदामः। तद् दीपोत्सवः सर्वत्र सर्वेषु आलयेषु अत्र अन्तः श्रीरङ्गस्य क्षेत्रस्य मन्दिरस्य अन्तः 250 सन्निधयः सन्ति। तत्र सर्वत्र दीपोत्सवः प्रचलति। सहस्रदीपोत्सवः इति वयं वदामः। अनन्तरम् अस्मिन् मासे धनुर्मासे शापमासे श्रीगोदापरिणयोत्सवः प्रचलति। यद्यपि श्रीगोदादेवी नवधन्विपुरात् अत्र आगत्य साक्षात् सन्निधौ गत्वा लयङ्गता इति वयं शृणुमः। तथापि श्रीगोदा विवाह उत्सवः अत्र प्रचलति। अनन्तरं मोक्षोत्सवः। अनन्तरं मकरसङ्क्रान्ति उत्सवः इति मकरमासे प्रथमे दिने पोङ्गल् अथवा सङ्क्रान्ति इति वदामः। तत्र सङ्क्रमण
रविसङ्क्रमणकाले सङ्क्रान्ति उत्सवः मकरसङ्क्रान्ति उत्सवः प्रचलति। अनन्तरं ग्रीष्मोत्सवः कोडैकालम् इति तमिळ्भाषायां वदामः। परन्तु अस्मिन् क्षेत्रे एव पवित्रोत्सवद्वयं प्रचलति इति विशेषः। एवम् अस्माकं सम्प्रदायः तु नित्योत्सवः, पक्षोत्सवः, मासोत्सवः, अयनोत्सवः, संवत्सरोत्सवः इति वर्षं प्रतिदिनम् उत्सवः इत्येव वयम् अनुभवामः। अनन्तरं मया न ज्ञायते तिलपद्मोत्सवः इति कश्चन अस्ति। एवं मृगयोत्सवः इति तत्र पारिवेट्टै इति तमिळ्भाषायां वदामः। तत्र धनुः एवं शरान् स्वीकृत्य भगवान् श्रीरङ्गनाथः लक्ष्मीनरसिंह आलयं प्रति गत्वा तत्र अम्बुपोडुदल् इति शरप्रेषणम् इति एकः उत्सवः। अनन्तरं पल्लवोत्सवः यथा हस्तिगिरि क्षेत्रे भवति तथा भवति अत्र। अनन्तरं पञ्चपर्वोत्सवः इति एकः। यदा यदा सूर्यग्रहणं वा अथवा चन्द्रग्रहणं वा भवति तदा ग्रहणोत्सवः भवति। ग्रहणसमये भक्ताः तत्र गन्तुं न अर्हन्ति, परन्तु श्रीमज्जनं भवति, तिरुमञ्जनं भवति। अनन्तरम् अस्य विशेषः भवतां स्मृतिपथे भविष्यति भवति भवेत्। किम् इत्युक्ते तेलुगु वर्षस्य प्रथमे दिने युगादि इति प्रथमे दिने श्री नम्बरमाळ् अथवा उत्सव दिव्यमङ्गलविग्रहस्य श्रीमज्जनं भवति इति तत् अत्र विशेषः। वयं वदामः सः तेलुगु मनुष्यः इति वदामः, तेलुगुजनः इति। एवं एतेषाम् उत्सवानां किं वैशिष्ट्यम् इति सर्वे अत्र महान्तः वदिष्यन्ति, परन्तु मम समयः सङ्कुचितः इति कारणात् परह्यः एव मया ज्ञातम् अत्र सदगोष्ठी प्रचलिष्यति इति। अनन्तरम् अद्यैव मया पुस्तकानि पठितानि। एवं मम भाग्यं तु अत्र भट्टाचार्याणां कृते पारमेश्वरसंहिता इति पाञ्चरात्र आगमः पाठ्यते इति मम भाग्यं। केचन आगच्छन्ति, गृहमागच्छन्ति, गृहे ते पठन्ति पारमेश्वरसंहिता। एवं पाञ्चरात्रेषु बहवः भागाः सन्ति। एवं अत्र इदानीं मम शीर्षकस्य मुख्यत्वम् अधिकृत्य परमार्थाः किं के इति यदा प्रश्नः क्रियते तदा प्रथमं तु सर्वत्र सर्वेषाञ्च न केवलं भारतदेशस्य परन्तु लोकस्य अथवा 14 लोकानां क्षेमः भवतु इति भगवद् आनुकूल्यम् इति अस्माकम् अपेक्षा भवति। तदेव उत्सवानां मुख्यत्वम्। एवं भवन्तः सर्वे जानन्ति भगवान् रूपपञ्चकेन भवति। पर व्यूह विभव अंतर्यामी अर्चा इति। अर्चावतारणम् एव केवलम् उत्सवाः वा इति पृष्टे एवं वयं प्रतिदिनं वा अथवा सप्ताहे एकं दिनं वा न्यूनातिन्यूनं मन्दिरं गच्छामः। तत्र भगवान् अत्र अस्ति इति अस्माकं मनसि स्थिरीकर्तव्यम् इत्येव अस्माकं गमनम्। एवं कुलशेखर आಳ್वार् राजा आसीत्, सः केरलदेशे आसीत्। तथापि प्रतिदिनं श्रीरङ्गं गन्तव्यम् इति तस्य आशा। एवं सर्वान् जनान् सः अपि प्रोत्साहयति स्म। एवं सः वदति, गुष्यते यस्य नगरे रङ्गयात्रा
दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम् प्रतिदिनं वदति रङ्गयात्रां कुर्मः वयं सर्वे रथ गज तुरग पदातयः अपि आगच्छन्तु इति एवं तस्य जीवने चरित्रद्वयम् आसीत् परन्तु इदानीं समयः नास्ति अनन्तरं भवन्तः जानन्ति एव तस्य भक्तिः अति उत्तमा आसीत् एवं सः मुकुन्दमाला इति संस्कृतस्तोत्रं यद्यपि तमिळ् द्राविडप्रबन्धाः लिखिताः तेन तथापि मुकुन्दमाला इति संस्कृतस्तोत्रमपि लिखितवान् अन्यतमः आಳ್वारः श्रीवैष्णव अग्रेसरः सः वदति षोडश पद्ये वदति कथम् अस्माकं भक्तिः भवतु इति अस्माकं भक्तिः बद्धेनाञ्जलिना अस्माकं करद्वयम् अञ्जलिं करोतु बद्धेन तत्र वियोगः मास्तु इति अस्माकं कराभ्याम् एवं बद्धेनाञ्जलिना अस्माकं शिरः तु अधः भवतु न तेन शिरसा अनन्तरं यदा यदा वयं दर्शनं कुर्मः भगवत् सेवां कुर्मः तत्र गात्र उद्गमः भवतु तत्र फुल्लः भवतु इति वदामः बद्धेनाञ्जलिना न तेन शिरसा गात्रैः सरोमोद्गमैः अनन्तरम् अस्माकं कण्ठः यद्यपि तिरुप्पावै वा दिव्यप्रबन्धं वा स्तोत्राणि वा वयं पठामः तदा अस्माकं कण्ठः गद्गदेन भवतु इति वदति बद्धेनाञ्जलिना न तेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन अस्माकं नयनयोः बाष्पं भवतु आनन्दबाष्पं भवतु इति वदामः नयनेन उत्कीर्ण बाष्पाम्बुना सः वदति आಳ್वारः नित्यं तच्चरणारविन्द युगल ध्यानामृतास्वादिनाम् वयं सर्वे श्रीरङ्गनाथस्य सन्निधिं गत्वा तत्र पादुकां पश्यामः पादुकायाः दर्शनं कुर्मः एवं श्रीरामपादुका कथं 14 वर्षाणि भरतेन पालितौ इति वयं जानीमः एवं पादुके एवं पादुकासहस्रे स्वामी देशिकाः वदन्ति निःशेषम् अम्बरतलं यदि पत्रिका स्यात् सप्तार्णवी यदि समेत्य मशी भवित्री वक्ता सहस्रवदनः पुरुषस्वयं चेत् लिख्येत रङ्गवति पादुकयोः प्रभावः इति वदति तत्र अन्यत् प्रयोजनम् अस्माकम् उत्सवानां परमार्थः तु एवं वयं गच्छामः सेवां कुर्मः बहिरागच्छामः सर्वं विस्मरामः कथम् आसीत् स्थलवृक्षः कः पुष्करिण्याः नाम किम् इति उक्ते श्रीरङ्गे विशेषतः पुष्करिणी द्वयमस्ति चन्द्रपुष्करिणी एवं सूर्यपुष्करिणी इति द्वयमस्ति अनन्तरं यथा श्रीसूक्ते वयं जानीमः आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुतन्तु मायान्तरायाश्च बाह्या लक्ष्मीः इति उक्तरीत्या साक्षात् श्रीरङ्गनायिका सन्निधौ प्राकारे बिल्ववृक्षः अस्ति प्रायशः परमशिवस्य मन्दिरेषु भवेत् एवं तत्र बिल्व दलानि अपि श्रीरङ्गनायिकायाः कृते अर्चनां कर्तुम् उचितानि इति वदामः एवं तत्र विशेषाः बहवः सन्ति परन्तु इदानीम् अस्माकं शीर्षकम् अधिकृत्य किञ्चित् अन्यत् वदामि अस्माकं चिन्ता तु जीवने अस्माकं जातकेषु के ग्रहाः
तत्र नवग्रह स्तोत्रं वयं प्रायशः पठामः, नवग्रहं नमस्कारं कुर्मः इत्यादि। नवग्रह सन्निधिः वैष्णवमन्दिरेषु नास्ति इति भवन्तः जानन्ति। एवं सर्वेषां ग्रहाणाम् अत्यन्त अतिशय शुभफल प्रदातृत्व सिद्धिः उत्सवेन अस्माभिः प्राप्यते। एवं वयम् उत्सवानां सेवा अस्माभिः कर्तव्या इति कारणात् उत्सवानाम् अभिवृद्धिः इति अस्माभिः परमार्थः इति अङ्गीक्रियते। भगवान् श्री वासुदेवः निरन्तरं निरापदं सम्पदं सन्तनोति इति अन्यः परमार्थः। वयं सर्वे जीवात्मानः सर्वेषां जीवात्मनाम् अचेतनवस्तूनाम् अपि चित् एवं अचेतनवस्तूनां च क्षेमः अस्तु इति परमार्थः। एवं भक्ताः अनेके आगच्छन्ति। इदानीं बहुभ्यः प्रदेशेभ्यः अत्र आगच्छन्ति। तेषां सम्मर्दः भवति। तस्मिन् सम्मर्दे अस्माकं सेवा भवति वा न वा, कति वादनानि तत्र स्थेयानि इति अस्माकं चिन्ता भवति। एवं भक्ताः प्रपन्नाश्च पञ्चमहायज्ञ अनुष्ठान तत्पराः भवन्तु इति उत्सवानां परमार्थः। अनन्तरं त्रयीपर आराधन निरताः वयं भवेम इति अस्माकम् आशा भवति। उत्सवानाम् अन्यः परमार्थः एषः। अनन्तरं षडङ्गयुत श्रुतितत्त्व विवेचन पराः वयं भवेम इति। सर्वदा भगवत्कथा श्रवणे बोधने च वयं निरताः अत्यन्त प्रीतियुक्ताः भवेम इति कारणात् एकम् उदाहरणं वदामि। श्रीरङ्गस्य मन्दिरस्य अन्तः गत्वा प्रदक्षिणं यदा वयं कुर्मः तदा श्री विष्णुसहस्रनाम स्तोत्रं वदामः। तत् सम्पूर्य घण्टाद्वये सन्निधिं सर्वां दृष्ट्वा पुनरागच्छामः। एवं तदा कथम् एवं अस्माभिः कथा ज्ञातव्या, कथम् एवं तत् बोधनम् अस्माभिः कर्तव्यम् इत्यादिकं पुनरपि कुलशेखराழ்वारस्य श्री मुकुन्दमालामेव पश्यामः। सः वदति, अस्माकं कलेबरः अस्ति। शरीरे जर्जरे भूते व्याधिग्रस्ते कलेबरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः इति वयं जानीमः। तत्र एकं श्लोकं वदामः। अच्युतानन्त गोविन्द नामोच्चारण भेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहम्। पुनरपि सत्यं सत्यम् इति वक्तव्यम्, अथवा विश्वासः नास्ति इति वदामः, महाविश्वासः नास्ति इति वदामः। सत्यं सत्यं पुनः सत्यम् उद्धृत्य भुजमुच्यते। वेदाशास्त्रं परं नास्ति न दैवं केशवात् परम् इति वदामः। एवं अत्र कथं कर्तव्यम्, अस्माकम् इन्द्रियाणाम् उपयोगः कथं कर्तव्यः इति। जिह्वे कीर्तय केशवम्। कुलशेखराழ்वार् राजा भवति, क्षत्रियः, तथापि अन्येषां वर्णाश्रमाणाम् उपदेशं करोति सः। एवं जिह्वे कीर्तय केशवम् मुररिपुं चेतो भज श्रीधरम्। किमर्थम् अस्माकं मनः श्रीधरं भज, चेतो भज श्रीधरम्। किमर्थम् अस्माकं पाणिद्वन्द्व सः सम्बोधनं करोति, हे पाणिद्वन्द्व समर्चय। अत्र अन्यः परमार्थः अच्युतकथाम्। एवं कर्णद्वय, हे कर्णद्वय शृणु निशमय इति आज्ञां करोति। सः राजा इति कारणात् आज्ञां पालनं करोति, आज्ञां करोति। एवं अच्युतकथां श्रोत्र
किमर्थम् अस्माकं नासिका जिघ्रघ्राण मुकुन्द पाद तुलसीं तिरुत्तुळा इति तमिळ् भाषायां वदामः तदेव प्रसादः न तु मुद्गान्नम् इति प्रतिदिनम् अस्मिन् धनुर्मासे दीयते सर्वेषु मन्दिरेषु तत् अनन्तरं स्वीकुर्मः प्रथमं तीर्थं श्रीपादतीर्थम् इति आचार्याणां लभ्यते चेत् अनन्तरं तुलसी एवं तुलसी ग्रहणं कथं भवति इति श्लोकत्रयं भवति जानन्ति भवन्तः तुलसी अमृतजन्मासि तदा त्वं केशवप्रिये केशवार्थं लुनामि त्वां वरदा भव शोभने मोक्षैकहेतोः धरणिप्रसूते विष्णोः समस्तस्य गुरोः प्रियेते आराधनार्थं पुरुषोत्तमस्य लुनामि पत्रं तुलसी क्षमस्व त्वन्मूले सर्वतीर्थानि त्वन्मध्ये सर्वदेवताः तदग्रे सर्ववेदाश्च तुलसीं त्वां नमाम्यहम् इति प्रथम संस्कृतपाठः मम आचार्याः रामस्वामी शास्त्रिणः इति अण्डामलै विश्वविद्यालये कृतवन्तः अनन्तरं मया वक्तव्याः गुरवः एते मम परिचयसमये उक्तवन्तः NS रामानुजताताचार्याः ततः पूर्वं राष्ट्रीयसंस्कृतविद्यापीठः यदा आरब्धः तिरुपतौ तदा डॉक्टर ND बालसुब्रह्मण्यमहोदयः आसीत् प्रांशुपालत्वेन सः मम सीनियर् मम अग्रजः आसीत् अण्णामलै विश्वविद्यालये इति सन्तोषेण अहं स्मरामि एवं गुरवः बहवः गुरूणां स्मरणम् आवश्यकम् स्वामी वेदान्तदेशिकः दयाशतके वदति दया इति देव्याः अनुग्रहः आवश्यकः इति कारणात् तिरुपति श्रीनिवास परब्रह्मणः देवी इति सः कल्पनया वदति प्रपद्ये तं गिरिं प्रायः श्रीनिवासानुकम्पया किमर्थम् एतत् श्लोकार्थम् अहं वदामि कारणं मम आचार्याः अण्णामलै विश्वविद्यालये श्रीनिवासशर्माणः एवं अनन्तरं मम प्राचार्यः संस्कृतविभागस्य अध्यक्षः आसन् तस्य नाम तेषां नाम श्रीवेङ्कटेश्वरः इति एवं सर्वत्र श्रीनिवासपरब्रह्मणः सम्बन्धः अस्ति एव एवं उत्तरार्धम् एवं भवति इक्षुसारस्रवन्त्येव यन्मूर्त्या शक्करायितं प्रथमं वयं तिरुमलाम् आरोढुम् इच्छामः तथा वयं साष्टाङ्ग नमस्कारं कृत्वा अनन्तरम् अस्माभिः पादाभ्यां वयं स्पृशामः इति क्षमापणम् अपराधक्षमापणं सम्प्रार्थ्य वयम् आरोहणं कुर्मः एवं तत्र गुरूणां स्मरणं कथं भवति इत्युक्ते प्रथमः गुरुः श्रीरङ्गनाथः स्वामी देशिकाः वदन्ति तस्य तमिळ् दिव्यप्रबन्धे என்னுயிர் தந்தளித்தவரை சரணம் விக்கியானிடவேன் அவர் குருக்கண் நிறைவணங்கி பின்னருளால் பெரும்பூதூர் வந்தவள்ளல் பெரிய நம்பி ஆள வந்தார் மணக்கால் நம்பி நன்னறியை அவர் குறைத்த உயர்கொண்டார் நாதமுனி சட்டகோபன் சேனநாசன் இன்னமத திருமகள் என்று இவரை முன்னிட்டு எம்பெருமான் திருவடியில் அடைகின்றேனே இது आचार्याणां पट्टिका दीयते देशिकै एवं अस्माभिः परमार्थः पुनः उत्सवानां नव नव उन्मेषशालि प्रतिभा समन्विताः वयं भवामः इति अनन्तरं वयं षड् हरि निर्जिताः भवन्तु अनन्तरं सारोग्याः अस्माकं शरीरस्य स्वास्थ्यम् आवश्यकम् कालिदासेन कुमारसम्भवे पंचमे सर्गे उक्तं शरीरमाद्यं खलु धर्मसाधनम् इति यद्यपि किमपि कर्तुं शरीरम् आवश्यकम् एवं अस्माकं शरीरं पोषितं भवति मात्रा समं नास्ति शरीर पोषणम् इति वदामः चिन्ता समं नास्ति शरीर शोषणम् इति वदामः सुभाषितेषु एवं अस्माकं चिन्ता तु अस्माकं जीवने बहु भवति
तेन कारणेन मन्दिरं गन्तव्यं, तत्र उत्सवाः द्रष्टव्याः। एवं वयं तु सदाचारसम्पन्नाः भवितुं भक्तान् अन्यान् प्रपन्नान् दृष्ट्वा वयम् इन्स्पिरेशन् स्वीकुर्मः, प्रभावं स्वीकुर्मः। एवम् अनन्तरम् अत्र अस्मिन् देशे, भारतदेशे सर्वे सुनीतिपतयः भवन्तु इति अस्माकं प्रार्थना। अस्मिन् कलियुगे किं भविष्यति, किं भवति इति वयं शृणुमः। तत्र अस्माकं मनसि क्लेशः भवति। एवं सर्वे सुनीतिपतयः इति उत्सवानां दर्शने अस्माकं मनः शुद्धं भवति इत्यपि वदामः। एवं वयं तु दयादिगुण अब्धिनिमग्नाः भवन्तु इति, यथा भगवान्, यथा रङ्गनायिका, यथा श्रीरङ्गनाथः, तथा यद्यपि भगवतः अनन्तकल्याणगुणानां अस्माकं किम् उच्यते, फालो अप् कर्तुं न शक्यं सम्पूर्णतया, तथापि दयादिगुणाब्धि निमग्नाः भवन्तु। श्रीरामानुजाचार्याः गद्यत्रये श्रीरङ्गगद्ये कांश्चन गुणान् वर्णयति। एवं परिमितानि एव पदानि सन्ति, तानि अपि वयं स्वीकुर्मः। अनन्तरं वयमपि भगवतः अवतारेषु अन्येषु रूपेषु च गुणान् स्मृत्वा वयं तत्र निष्ठा भवामः। भगवद्भागवत कैङ्कर्यप्राप्तिः एव मोक्षः इति उच्यते, चतुर्थः पुरुषार्थः। एवं कैङ्कर्यप्रियाः भवन्तु सर्वे। अनन्तरं मुख्यतया अस्माकं दक्षिणप्रदेशेषु जलम् आवश्यकं, तीर्थम् आवश्यकं, शुद्धं उदकम् आवश्यकम्। एवं नद, नदी, तटाक, पल्वल, कूप, ह्रदादयः सम्पूर्ण शुद्धोदकाः अपि उत्सवानां परमार्थः। कथम् एवं सम्बन्धः क्रियते चेत्, अत्र अस्य श्रीरङ्गमन्दिरं तु अत्र मन्दिरं तु बहु विशालः भवति इति जानीमः। तत्र विशालः इति कारणात् वायोः दूषणं नास्ति इति वदामः, एर् पोल्यूशन् इति न अस्ति इति वदामः। एवं तत्र उदकानि अपि शुद्धानि भवन्तु इति अस्माकम् आशा भवति। अनन्तरं यथा कुटुम्बे तथा भारतदेशे धनधान्यसमृद्धिः, वयं वदामः सुभिक्षा भवतु इति। सर्वेषां भद्रमस्तु इति वयं वदामः। भवद्भ्यः च मम च वयं वदामः भद्रमस्तु, सर्वे भद्राणि पश्यन्तु। श्रीपराशरभट्टः अत्र श्रीरङ्गनाथेन बाल्याद प्रभृति वर्धितः इति कारणात् कूरेशस्य पुत्रः, सः वदति अन्तिमे श्रीरङ्गे ससुखम् इति वदति। नेगेटिव् पदानि वयं त्यजामः। ससुखं दीर्घायुषः संवत्सरं, यथा वेदः वदति शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति इति वदामः। एवं तैत्तिरीयोपनिषदि अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या इति आशीर्वादः क्रियते। एवं सभाजनं क्रियते। अनन्तरम् इदमपि वयं वक्तुम् इच्छामः। किम् इति इत्युक्ते अस्मिन् मासे विशेषतः श्रीप्रबन्धस्य
पाशुरम् इति वदामः पद्यानि पठ्यन्ते अर्थः ज्ञायते इति सर्वत्र 33 अधिक 200 उपन्यासकाः कुर्वन्ति प्रतिदिनम् अस्मिन् मासे मासम् अद्य अस्मिन् मासे 29 दिनानि एव सन्ति इति कारणात् सर्वत्र सर्वे उपन्यासान् कुर्वन्ति तत्र द्वयं वदामि अत्र रागेण कृपया क्षमां प्रार्थये तृतीयं पद्यम् एवम् आरभिरागे भवति तद् एतत् पद्यम् आशीर्वादाय विवाहेषु प्रयुज्यते ओङ्गि उलगळन्द उत्तमन् पेर् पाडि नामसङ्कीर्तनम् आवश्यकम् सामूहिक नामसङ्कीर्तनम् आवश्यकम् तदर्थम् उत्सवं गच्छामः देवालयं गच्छामः देवकुलं गच्छामः ओङ्गि उलगळन्द उत्तमन् पेर् पाडि நாங்களும் பாவைக்கு சாற்றி நீராடினால் தீங்கின்றி நாடெல்லாம் திங்கள் மும்மாறி பெய்து ஓங்கு பெரும் சென்னல் ஒடுக்கையலுகட பூங்குவளை போதில் பொறிவண்டு கண்படுப்ப தேங்காதே புக்கிருந்து சீர்த்த மூலை பற்றி வாங்க கூடம் நிறைக்கும் வள்ளல் பெரும் பசுக்கள் நீங்காத செல்வம் நிறைந்தேலோ ரெம்பாவாய் நீங்காத செல்வம் நிறைந்தே इति तत्र समापनं कुर्मः तत्र वल्लल् पेरुं पशुक्कल् इत्युक्ते वदान्याः धेनवः के इत्युक्ते काः इत्युक्ते आचार्याः स्वज्ञानं मानवकेभ्यः छात्रेभ्यः वितरन्तु इति अस्माकम् आशा एवं मन्दिरं गच्छन्तु उत्सवान् पश्यन्तु तत्र कैङ्कर्यं कुर्वन्तु इति उपदेशं करोति आचार्यः एवं अस्माकम् उत्सवाः आवश्यकाः सेवां कर्तुं सन्दर्भाः लभ्यन्ते इति कारणात् उत्सवाः आवश्यकाः एवं श्री पराशरभट्ट आचार्याः वदन्ति श्रीकुण्डरत्नकोशे ससुखं दीर्घायुषः सुहृद्वर्गेण तत्रापि एकं वदति पदं निष्कण्टकम् इति वदति तद् उपद्रवो मास्तु इति सुहृद्वर्गेण कथं वयं भवितुम् अर्हामः इत्युक्ते भगवत् पाद सरोज सरोर्ह अन्तः रजस्याम वयं जानीमः तोण्डरडिपुडियाळ्वार् इति आसीत् तस्य नाम संस्कृते भक्ताङ्घ्रिरेणुः एवं वयमपि भागवतानाम् अङ्घ्रिरेणुः भवितुम् अर्हामः इति वदामः अस्माकं पूर्वं मया उक्तं शरीरसौख्यमपि आवश्यकं तनुसौख्येन किम् अत्र इदानीं मुख्यत्वं कावेर्यादि बहूनां नदीनां पुण्यनदीनां जलम् आवश्यकम् एवं ते वर्धन्ताम् इति श्रीमद् रामायणे वयं जानीमः फल आरम्भे पारायणेपि अथवा अन्तिमेपि फलश्रुतिः भवति एवं कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गश्च वर्धताम् स्वस्ति प्रजा सर्वे जानन्ति स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः तत्र अधोरेखां कुर्वन्तु एतानि पदानि एवं न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे वर्णाः सर्वे आश्रमवासिनः तेषां सौख्यं भवतु इति अस्माकं विशालमनः एवं वसुधैव कुटुम्बकम् इति वयं सर्वत्र उद्घोषणं कुर्मः तथापि वयं प्रार्थनामेवं भगवतः सन्निधौ उत्सवेषु विशेषतः परमार्थं प्राप्तुं वयम् इदानीम् एवं कुर्मः समीपकाले मया अधीतं यथा पेरियाळ्वार् विष्णुचित्तः कृतवान् तथा
गुरुमुखम् अनधीत्य इति अहं पाठितवान् कञ्चन मयापि विदितं किम् इत्युक्ते अश्वमेध भागे निकामे निकामे नः पर्जन्यो वर्षतु इत्याह निकामे निकामे हवै तत्र पर्जन्यो वर्षति एवं समये पर्जन्यः वर्षतु वासुदेव आज्ञया वासवः अस्माकं वृष्टिं ददातु न हि अनावृष्टिः न हि अतिवृष्टिः एवं कथं प्रार्थना कर्तव्या इति श्री गोदादेवी अस्माकम् उपदेशं करोति चतुर्थे पद्ये तिरुप्पावै इति प्रबन्धे वराळि रागे भवति पाशुरं सर्वत्र पद्यानि गीतानि भवन्तु इति न केवलं पठितव्यानि इति आडिमळै कण्णा ஒன்று நீ கைகரவேல் ஆழியுள் பூக்கு முகர்ந்து கோடாத்தெறி ஊழி முதல்வன் உருவம் போல் மெய் கருத்து பாழியன் தோளுடை பற்பனாபன் கையில் ஆழி போல் மின்னி பலம் பூரி போல் நின்றதிர்ந்து தாழாதே சார்கம் உதைத்த சரமழை போல் வாழ உலகினில் பெய்திடாய் நாங்களும் வாழ பெய்திடாய் நாங்களும் மார்கழி நீராட மகிழ்ந்தெல்லோரும் பவாய் सर्वे वयं जानीमः मार्गळी इति तमिळ् भाषायाम् एवं धनुर्मासः ब्राह्ममुहूर्तः देवानाम् इति जानीमः एवं तस्मिन् तेषां ब्राह्ममुहूर्ते वयं प्रार्थनां कुर्मः चेत् प्रातःकाले सुप्रभातं भविष्यति इति वयं निश्चयेन वक्तुं शक्नुमः एवं मम भाग्यं तु श्री रङ्गरामानुजाचार्यलु एवं आगमविभागस्य अध्यक्षाः श्री विष्णुभट्टाचार्यलु च झटिति मम प्रार्थनाम् अङ्गीकृत्य मम भाषणम् अत्र एतावत् मम वयः इत्यपि 70 उपरि भवत्यपि इदानीमेव भाग्यं लब्धम् इति भवतां सर्वेषां श्रोतृमहाभागानां सर्वेषां भक्तानां प्रपन्नानां विशेषतः श्रीवैष्णवानां धन्यवादं वितरामि एवं कार्तज्ञं निवेदयामि सर्वेभ्यः मया पूर्वं प्रार्थितं सार्धषड्वादने मम उपन्यासः अत्र पलहारी पुरुषोत्तम रामानुजजीय मठे तत्रापि श्री वेङ्कटेश परब्रह्मणः सन्निधौ एव मम उपन्यासः प्रतिदिनं भवितुमर्हति सार्धषड्वादने तत्र गन्तव्यमिति कारणात् पूर्वं मया प्रार्थितं पूर्वमेव मया मम उपन्यासस्य विरामं करोमि इति बहुकालात् पूर्वं संस्कृत संभाषण सामर्थ्यम् अधिकमासीत् इदानीं किञ्चित् अपरिचयः आसीत् इति कारणात् सम्भाषणं कर्तुं जनाः समीपे न सन्ति इति कारणात् इदानीं किञ्चित् तत्र दोषः भवेत् अवश्यं दोषाः क्षन्तव्याः इति सर्वेषां पादयोः
मनसा सह इति तथा वयमपि पदानां अन्वेषणं कुर्मः इति उक्त्वा कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। मम गुरवः अपि वेङ्कटेशः इति तस्य चरित्रमपि भवन्तः सम्यक् जानन्ति। धन्यवादाः पुनः। धन्यवादाः प्रियाः। इदानीं श्रीमद्भिः कथिते विषये दासस्य लघु शङ्का वर्तते। लघु प्रश्न यदि जानामि वदामि, उत्तरं ददामि। जानन्ति तथापि तत्र श्रीमद्भिः विभिन्नाः परमार्थाः उक्ताः सन्ति। तेषु षडङ्गयुत श्रुतितत्त्वविवेचनमपि तत्र उत्सवानां परमार्थः इति श्रीमद्भिः उक्तमस्ति। तस्मिन् विषये किञ्चित् अस्मान् उद्बोधयति। यथा महाभाष्ये पतञ्जलि महर्षयः वदन्ति तथा वेदः ज्ञेयः, अर्थः अपि ज्ञेयः। एवं षडङ्गाः वेदाः अध्येतव्याः इति। एवं उत्सवेषु मन्दिरस्य अन्तः गत्वा यजुर्वेदम् अवधारे इति वदन्ति वा अवतारे इति वदन्ति वा न जानामि, परन्तु एवं ऋग्वेदं, यजुर्वेदं, सामवेदं, अथर्ववेदं, दिव्यप्रबन्धं, पुराणम्, इतिहासम् इति बहुषु बहूनां पुस्तकानां तत्र उद्धरणं तत्र क्रियते। एवं पण्डिताः एव तत् कर्तुं शक्नुवन्ति। पण्डिताः इत्युक्ते वेदज्ञाः, वैदिकाः। तत्र उत्सवानां तेषामपि भागः अस्ति उत्सवेषु। तत्र दिव्यप्रबन्धानां 400 तमिळ् द्राविड दिव्यप्रबन्धानां व्याख्यानमपि उपनिषदां वाक्यानां अनुसारेण एव भविष्यति। एवं सर्वत्र सम्बन्धः भवति। यद्यपि तमिळ् भाषया अस्माकं शात्रुमुरै इति वदामः, अन्तिमे पूजायाः अन्तिमे वदामः, सर्वत्र वेदस्य सम्बन्धः भवति इति कारणात् षडङ्गवेद अध्ययनं कुर्वन्तु इति उत्सवाः प्रोत्साहं कुर्वन्ति इति वदामः। अनन्तरं कलहारकुसुमोत्सवः इति श्रीमद्भिः उक्तं। कस्मिन् मासे निर्वाह्यते? इदानीं स्मृते प्रणयकलकः इति तत्र हास्यार्थं पुष्पैः भगवन्तं रङ्गनाथं भगवन्तं एम्बेरुमान् सेवा तत्र भविष्यति उत्सवः। कस्मिन् मासे इति ज्ञातुं प्रायः तस्य जननं यथा आसीत् तथा एव। क्षम्यताम्, अनन्तरम् अवश्यं वाट्साप् सन्देशद्वारा प्रेष्यते इति वदामि। केचन उत्सवाः मया न परिचिताः इति, यद्यपि 49 वर्षेभ्यः पूर्वम् अत्र आगतः। अवश्यं सूचयिष्यामि। अवश्यं। धन्यवादाः। एतावत्पर्यन्तम् अस्माकं प्रार्थनाम् अङ्गीकृत्य सोत्साहं स्वैरेव समागत्य अस्याम् अन्तर्जालीय संगोष्ठ्या अस्माकं प्रार्थनाम् अङ्गीकृत्य समागतवन्तः। तत्र अस्माकं सौभाग्यवशात् तिरुनारायण रङ्गस्वामी आचार्य महोदयाः, प्रोफेसर् आचार्याः भवन्ति। ते अत्यन्त श्रद्धया नैकान् अंशान् तत्र अन्तर्जाले विद्यमानानां सर्वेषां कृते छात्राणाम् अस्मत्सदृशानां
तत्र सर्वेषां श्रद्धालूनां कृते उपदिष्टवन्तः। ते च आचार्याः तत्र परमार्थविषये उत्सवाः किमर्थं करणीयाः। वस्तुतः एकस्मिन् पट्टणे वा ग्रामे वा नगरे वा देवालयः एव अत्यन्तविशिष्टतमः भवति। प्राचीनकाले देवालयम् आदौ निर्माय तदनन्तरं ग्रामनिर्माणं भवति इति तत्र आसीत् नियमः। यतोहि देवालयनिर्माणात् अनन्तरमेव ग्रामे तत्र सर्वाः वीथ्यः सर्वे जनाः तत्र आगच्छन्ति, सर्वाणि गृहाणि निर्मीयन्ते च। किन्तु कालान्तरे देवालयः एकस्मिन् कोणे अभवत्। सः विषयः अन्यः। देवालयानां विशेष फलं भवति उत्सवसन्दर्शनम्। साधारणरूपेण देवालयं प्रति सर्वे गच्छामः, तत्र सामान्यः विषयः भवति, किन्तु उत्सवेषु देवालयं प्रति अवश्यं गन्तव्यम्। उत्सवेषु भगवान् विशिष्टरूपेण अलङ्कृत्य सर्वान् भक्तान् अनुगृह्णाति। ग्रामवीथिषु तत्र महता उत्सवेन, तत्र तमिळुभाषायाम् उच्यते पुरप्पाट् इति। पुरप्पाट् ऊरेगिम् इति आन्ध्रभाषायाम् ऊरेगिम्। किमर्थं भगवान् उत्सवरूपेण महता उत्सवेन आगच्छति चेत् अस्मत्सदृशानां सर्वेषां पापानां, तत्र अस्माभिः कृतानां पापानां विनाशार्थमेव भगवान् दिव्यमङ्गलविग्रह दर्शनं कृत्वा अस्मान् उद्धरति इति प्रधान तत्र परमार्थः भवति। उत्सवेषु तत्र यः भगवान् दिव्य अलङ्काररूपवान् भवति, तस्य दर्शनेन अस्माभिः ज्ञाताज्ञातकृतानां पापानां सर्वेषामपि तत्र नाशः भवति। तत्र उच्यते उपचारापदेशेन अपचारान् कृतान् इति यः विषयः अस्ति। उपचाररूपेण सर्वे अपचाराः वयं कुर्मः। पाञ्चरात्रागमशास्त्रं किं निर्दिशति? षट्षष्टि दोषाः वयं देवालयं प्रति गत्वा अज्ञात्वा कुर्मः इति वदति। षट्षष्टि दोषाः भवन्ति। 66 तत्र मिस्टेक्स् वयं कुर्मः देवालये। तदपि पुनः न्यूनीकृत्य 32 दोषाः निश्चिताः सन्ति। तेषु प्रधानः भवति उत्सवेषु भगवतः दर्शनं यदि वयं न कुर्मः, सः महान् दोषः भवति। यदा भगवतः उत्सवादयः भवन्ति, ब्रह्मोत्सवादयः, पवित्रोत्सवादयः, मासोत्सवादयः, पक्षोत्सवादयः ये भवन्ति, तेषु सर्वेषु उत्सवेषु सर्वेपि ग्रामीणाः भागगृहीतारः भवेयुः। तेन तेषां जीवने ये दोषाः, पापाः, ज्ञाताज्ञातदोषाः भवन्ति, सर्वेपि नश्येयुः इति प्रधानः परमार्थः भवति। अनन्तरम् आचार्यैः संसूचितं विशेषरूपेण ग्रहाणाम् अत्यन्त आनुकूल्यता सिद्धिर्भवति। उत्सवानां सन्दर्शनेन ग्रहाणां, सर्वेपि सम्प्रति लोके नवग्रहेः पीड्यमानाः सन्ति। ग्रहाणां तत्र दर्शनेन सर्वेषां तत्र पीडा या भवति, सा पीडा सर्वेषां ग्रहाणामपि प्रधानभूतः यः भवति भगवान् विष्णुः, सः भगवान् अस्मान् अनुगृह्णाति। एवमेव अस्माकं वेदान्तदेशिकमहोदयाः दशावतारस्तोत्रम् इति एकः स्तोत्रं लिलिकुः। तस्मिन् स्तोत्रे भगवान् विष्णुः दशसु अवतारेषु अवतीर्य दशविध अवतारेषु अपि नवग्रहाणामपि सः रक्षा अकरोत् इति हेतोः तेन स्तोत्रपठनेन सर्वेषामपि ग्रहाणां ये दोषाः भवन्ति, ग्रहदोषाः, ते सर्वे नश्येयुः इति पूर्वाचार्यैः सुष्ठु निरूपितं वर्तते। अतः दोषाः अपि उत्सवानां दर्शनेन गच्छन्ति इति। अनन्तरम् आचार्यैः रङ्गस्वामी महोदयैः निरूपितं तत्र षडङ्गयुत श्रुतितत्त्वविवेचनम्।
षडङ्गयुत श्रुतिभिः तत्र श्रुतयः तत्र उपदिश्यन्ते उत्सवेषु। यदा भगवतः उत्सवः भविष्यति तत्र आदौ श्रीवैष्णव आलयेषु श्रीवैष्णव क्षेत्रेषु यदा भगवान् महता उत्सवेन वीथिषु गच्छति तत्र भगवतः पुरोभागे नालायर दिव्यं प्रबन्धमिति दिव्यसूरिणां तत्र चतुस्सहस्रं दिव्यप्रबन्ध गानानि अग्रे गच्छन्तः भवन्ति। पृष्ठभागे तत्र वेदपठनं पुराणपठनं रामायणं वा महाभारतं वा भागवतं वा इत्यादीनां वेद षडङ्गयुतानां ग्रन्थानां पठनं तत्र चलति। अतः उत्सवानां परमार्थः षडङ्गयुतश्रुतितत्त्वविवेचनमिति श्रीमता यदुक्तं तद् अत्र निष्कर्षं निरूपितं वर्तते। अनन्तरम् आचार्याणां स्मरणं सेवनं। यदा वयम् उत्सवाः निर्वहामः एकस्मिन् देवालये उत्सवं प्रति गच्छामः अस्माकं पूर्वाचार्याः अस्माकं मित्रमणयः सर्वेपि तत्र उत्सवेषु समागच्छन्ति। यदा एकस्मिन् ग्रामे उत्सवः भवति चेत् सर्वेपि तत्र सम्मिलिताः भवन्ति। आचार्याः तथैव प्राचार्याः सर्वेपि बान्धवाः गुरवः सर्वेपि तत्र समागच्छन्ति उत्सवं प्रति। तेन आचार्याणां पादस्पर्शनेनापि अस्माकं सर्वहितलाभः भवति इति हेतोः उत्सवानां परमार्थः पूर्वाचार्याणां दर्शनमपि भवति इति निरूपितम्। एवमेव नवनवोन्मेषशक्तितेजो विवर्धनं भवति। अस्माकं शरीरं तदा अस्माकं मनः अस्माकं बुद्धिः सर्वमपि सर्वदा पापबुद्ध्या एव पापमार्गेणेव चरति। एते सर्वेपि चरन्ति। तेषां पापानां निवृत्त्यर्थं सर्वदा भगवतः मन्दिरं गत्वा उत्सवेषु भगवन्तं वयम् अवश्यं प्रार्थनां करणीयम्। हे भगवन् किमिति प्रार्थनीयम्? अस्माकं ज्ञाताज्ञातदोषाणां नाशः कुरु। तेन अस्माकं मनः शुद्धिर्भवति, शरीरस्य पवित्रता भवति, तथैव आत्मनः शुद्धिरपि भविष्यति। अतः नवनवोन्मेष प्रतिदिनं नवनवोन्मेष तेजो वृद्धिर्भवति। अत एव उत्सवसमयेषु लक्षशः जनाः लक्षशः भक्ताः तत्र देवालयं प्रति समागच्छन्ति। अस्माकं तिरुमलक्षेत्रे वा श्रीरङ्गक्षेत्रे वा यादवाद्रौ मेलुकोटक्षेत्रे वा सिंहाचल एवं भद्राचल इत्यादिषु क्षेत्रेषु यदा उत्सवाः भवन्ति तस्मिन् समये सर्वेपि जनाः अहमहमेकतया भगवतः विषये या भक्तिः या प्रीतिर्भवति तया प्रीत्या श्रद्धया च समागच्छेयुः। तत्र आबालगोपालमपि जनाः अवश्यं महत् कष्टं ऊढ्वा अपि तत्र व्ययोऽपि महद्धनं व्ययोऽपि ते सर्वेपि भगवतः दर्शनेन किञ्चित् काल भगवद्दर्शनेनापि अस्माकं पापराशयः नश्यन्ति इति भावनया सर्वे आगच्छन्ति। अतः सामान्यदिनेषु देवालयगमनापेक्षया विशेष उत्सवदिनेषु तथा ब्रह्मोत्सवविषयेषु समयेषु च यदि जनाः गत्वा तत्र अस्माकं शास्त्रमपि उपदिशति रथस्थं केशवं दृष्ट्वा इति। रथमध्ये तत्र विराजमानं भगवन्तम् अस्माकम् आळवन्दार् महोदयाः ये भवन्ति पूर्वाचार्याः यामुनाचार्याः तत्र भगवतः दिव्यमङ्गलविग्रहं वर्णयन्ति। प्रबुद्धमुग्धाम्बुज चारुलोचनं सुबिभ्रमभ्रुवतलमुज्ज्वलाधरं शुचिस्मितं कोमलगण्डमुन्नसं ललाटपर्यन्त विलम्बितालकं परत्किरीटाङ्गितहारिकण्ठिका मणीन्द्र काञ्चीपुरं नूपुरादिभिः लतस्वरस्या वनमालवेद्य चकद्धयस्या भवनं भुजान्तरं तव प्रियं धाम यदीय जन्मभूमि जगत्समस्तं तव पादसंश्रयं यदर्थमम्भोधिरमन्त्यवन्ति च इति रूपेण अद्भुतरूपेण तत्र या श्लोकपरम्परा वर्तते तस्यां परम्परायां भगवतः दिव्यमङ्गलविग्रहस्य वर्णनं ते चक्रुः यामुनाचार्याः। एवमेव अन्येऽपि आचार्याः पराशरभट्टारकाः एवं भगवद्रामानुजाचार्याः वैकुण्ठगद्येऽपि भगवन्तं श्रीमन्नारायणम् अद्भुतरूपेण तान्येव वाक्यानि ते स्वीकृत्य तत्र गद्यं रचयामासु भगवद्रामानुजाचार्य स्वाचार्याणां पदान्येव तत्र ते उपयुक्तवन्तः।
तादृशविशिष्टपदानि यामनाचार्याः प्रयुक्तवन्तः। अतः तादृशविशिष्टं दिव्यमङ्गलविग्रहं परमात्मानं तत्र उत्सवरूपेण यदा भगवान् बहिरागच्छति, मन्दिरात् बहिरागच्छति, तं भगवन्तम् अस्माभिः संसेव्य अस्माकम् आत्मनः, अस्माकं शरीरस्य, अस्माकं जन्मनस्य च तत्र परिपूर्तिः प्राप्तव्यमिति अत्र उत्सवानां प्रधान उद्देश्यं भवति। एतेषां सर्वेषां परमार्थानां विषये आचार्याः श्रीमान् रङ्गस्वामी महोदयः, तिरुनारायण रङ्गस्वामी महोदयः अद्भुतरूपेण अस्मान् उद्बोध्य अस्मान् सर्वेपि तोषितवन्तः। अतः अहम् आचार्यः अतः अस्मिन् सन्दर्भे तेषां कृते अस्माकं विश्वविद्यालयस्य पक्षतः विशिष्य एते विश्वविद्यालयस्य उपरि अत्यन्तं प्रेम्णा श्रद्धया प्रीत्या समागताः। वयसि यथा ते ज्येष्ठाः तथापि तेषां ज्ञानमपि अपारमस्ति। वयम् अत्र सर्वेपि साक्षीभूताश्च। अतः तेषां कृते अस्माकं विश्वविद्यालयस्य पक्षतः, अस्याः कार्यशालायाः पक्षतः, अस्माकं विभागपक्षतस्य हार्दान् धन्यवादान् वितरामः। वयं किं वा वक्तुं प्रभवामः तेषां तत्र प्रवचनविषये। यत्किमपि उक्तं तत्सर्वं न्यूनमेव भवेत्। तादृशमहान्तः अस्माकं पूर्वकुलपतितराणां ताताचार्याणां शिष्याः इत्युक्ते किमपि वक्तव्यस्य अपेक्षा एव न भवति इति अस्माकं भावना। अतः अस्यां सङ्गोष्ठ्यां ये च सर्वेपि अन्तर्जालमाध्यमेन समागताः औत्साहिकाः श्रद्धाळवः आचार्याः तथा छात्राः सर्वेपि, तेषां सर्वेपि अस्माकं पक्षतः, कार्यशालायाः पक्षतः, विभागपक्षतः हार्दान् धन्यवादान् वितीर्य अयं कार्यक्रमः अत्र विरम्यते। पुनः श्वः प्रातः 8:30 अस्माकं प्रार्थनाम् अङ्गीकृत्य अहोबिलक्षेत्रम् आन्ध्रदेशे यत्र भगवान् श्रीमन्नारायणः नरसिंहरूपेण अवतीर्य हिरण्यकशिपुं जघान तं क्षेत्रं भवति अहोबिलं, परमपावनक्षेत्रं। तस्मिन् क्षेत्रे उत्सवाः पाञ्चरात्रमार्गेण कथं तत्र आचरिष्यन्ति इत्यमुं विषयमुद्दिश्य तत्रस्थाः प्रधानार्चकाः श्रीमान् के.पी. वेणुगोपालाचार्य महोदयाः अत्यद्भुतरूपेण श्वः प्रातः अस्माकं कृते उद्बोधयिष्यन्ति। अतः सर्वेपि छात्राः, सर्वेपि श्रद्धालवः आचार्याः सम्प्रार्थ्यन्ते यथाशक्ति ससमयं सश्रद्धं समागत्य इमाम् अन्तर्जाल इमां सङ्गोष्ठीं तत्र सङ्गोष्ठ्याश्च शोभाम् अभिवर्धयन्तु इति सम्प्रार्थ्य सम्प्रति अयं कार्यक्रमः मङ्गलाचरणेन समाप्यते। श्रियः कान्ताय कल्याणनिधये निधयेद्धिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। धन्यवादः। एतावता राष्ट्रीय संस्कृत fly to the uncontacted tribe. You're going to no man's land. I don't even know where to take. राष्ट्रीय संस्कृत विश्वविद्यालयस्य तिरुपतिस्थ विद्यालयस्य पाञ्चरात्र आगम कार्यशालायां दासस्य जनस्य भाषणं संस्कृतेन आसीत् इति इदानीं भवन्तः शृण्वन्ति स्म। एवं वयं वदामः श्री पादुकासहस्रे स्वामी देशिकैः यथोक्तं नवग्रहदोषाः भवेयुः अस्माकं जीवने जातकेषु। एवं तत्र परिहारः एकस्मिन् श्लोके उच्यते आचार्यैः। कनकरुचिरा काव्याख्याता शनैश्चरणोचिता श्रितगुरुबुधा भास्वद्रूपा द्विजाधिपसेविता विहितविभवा नित्यं विष्णोः पदे मणिपादुके त्वमसि महती विश्वेषां न शुभा ग्रहमण्डली इति पादुकारूपेण नवग्रहाणां नमस्काराः क्रियन्ते। एवं वयं सन्तोषेण जीवनं यापयामः इति उक्त्वा
वादिद्विपशिरोभङ्गपञ्चाननपराक्रमः श्रीमान् वेङ्कटनाथार्यश्चिरं विजयतां भुवि इति श्रीपद्मावती समेत श्रीवेङ्कटपरब्रह्मणे नमः इत्युक्त्वा विरम्यते। धन्यवादाः।